इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्याः वार्ताः। राष्ट्रियान्वेषणाभिकरणेन अष्टोत्तर 2000 वर्षे मुम्बई नगरे आततायिनः कृताक्रमणस्य मुख्य षड्यन्त्रकारी तहव्वुर राणाख्यो क्रूरकर्म निगडित्वा अमेरिकादेशात् भारतम् आनीतः। सर्वोच्च न्यायालयः वक्फ विध्याधारितानां प्रकरणानां वादश्रवणं करिष्यति। भारतस्य वस्तु सेवा निर्यात विनिमयं कीर्तिमतः 20,800 अरब डॉलर मितात् अग्रे गतम्। जैन समुदायस्य 24तमस्य अन्तिमस्य तीर्थंकरस्य भगवतः महावीरस्य जयन्ती अद्य सम्पूर्णे भारतवर्षे धार्मिक आनन्दैः सह आचर्यते। पर्वोऽयं जैन समुदाय द्वारा हर्षोल्लासेन आमान्यते। अपि च आईपीएल क्रिकेट क्रीडा मालायाम् अद्य सन्ध्यायां रॉयल चैलेंजर्स बेंगलौर इति दलस्य सामुख्यं डेल्ही कैपिटल्स इति दलेन सह चेन्नई नगरस्थे एम चिन्नास्वामी क्रीडाङ्गणे भविष्यति। अथ वार्ताः विस्तरेण। राष्ट्रियान्वेषणाभिकरणेन अष्टोत्तर 2000 वर्षे मुम्बई नगरे आततायिनः कृताक्रमणस्य मुख्य षड्यन्त्रकारी तहव्वुर राणाख्यो क्रूरकर्म निगडित्वा अमेरिकादेशात् भारतम् आनीतः। केन्द्रीय मन्त्रिणा पीयूष गोयलेन सामाजिक प्रसारतन्त्र जाले प्रेषिते सन्देशे प्रोक्तं यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः दृढ संकल्पेन अद्य मुम्बई आक्रमणकारिणं निकृष्टतमं क्रूरकर्माणं कठोर दण्डाचारः विधास्यते। विषयेऽस्मिन् तेन कांग्रेस दलमपि आक्षिप्तम्। ये मोदी जी का दृढ़ संकल्प था कि जिन लोगों ने हमारे देश पर आंख उठाई उनको सख्त से सख्त सजा मिले, और आज हर भारतवासी को गर्व है मोदी जी पर। विशेषकर हम सब मुंबई कर कृतज्ञ हैं मोदी जी के कि ऐसे लोग जिन्होंने हमारे देश के ऊपर हिंसक हमला किया था उनको हम भारत के धरती पर भारत के कानून के अंतर्गत सजा दिलाएंगे। प्रकरणमिमं ध्यात्वा राष्ट्रियान्वेषणाभिकरणेन सह पटियाला हाउस न्यायालयं निकषा सुरक्षा व्यवस्था सुदृढतरा कृता अस्ति। प्रत्यर्पणस्य अन्तिमे प्रयासेऽपि असफलः सन् तहव्वुर राख्यो आततायी भारतमानीतोऽस्ति। यतो हि अमेरिकादेशीयेन न्यायालयेन तस्यावेदनं निरसितम्। ह्यः केन्द्रीय गृहमन्त्रिणा अमितशाहेन उक्तं यत् राणा तहव्वुरस्य प्रत्यर्पणं मोदिनः प्रशासनस्य कौटनीतिकी सफलता वर्तते इति। तेनोक्तं यत् भारत प्रशासनस्य कर्तव्यम् अस्ति यत् भारतेन ते सर्वे जनाः पुनरानेतव्या ये भारतीय जनैः सह कृतदुराचारेण सम्बद्धाः सन्ति। एकेन नैजिक वार्तावाहिन्या सह भाषमाणेन श्रीशाहेन भणितं यत् एतत् भारताय महत्वपूर्णमस्ति यत् तहव्वुर राणा दृशा आततायिनः भारतीय न्यायालयानां सामुख्यं करिष्यन्ति इति। मोदी सरकार का प्रयास है कि जिन लोगों ने भी भारत की जमीन, भारत का सम्मान और भारत के नागरिकों के साथ दुर्व्यवहार किया है वो हमारे कानून के जद में लाना चाहिए। और मैं मानता हूँ राणा का यहाँ वापिस आना ये मोदी सरकार की कूटनीति की बहुत बड़ी सफलता है। केन्द्र प्रशासनेन अधिवक्तारं नरेन्द्र मान इत्यमुं गृहमन्त्रालयस्य नवीन सचिवः नियुक्तोऽस्ति। 11 मुम्बई आततायी प्रकरणस्य आरोपिनः राणा तहव्वुरस्य प्रकरणेन सह अन्येषु प्रकरणेष्वपि प्रकरण संचालनाय सुकरता स्यादिति धिया अधिवक्तारं सचिवत्वेन नियुज्यते इति मन्यते। केन्द्रीय गृहमन्त्रालयेन एकस्मिन् राजपत्रे घोषितं यत् श्रीमानः अग्रिमवर्षत्रयाय राष्ट्रिय राजधानी क्षेत्रे तस्य परिवेशि क्षेत्रेषु च राष्ट्रियान्वेषणाभिकरण पक्षतः न्यायालयेषु प्रकरण पञ्जीकरणाय प्रकरणानां निरीक्षणाय च नियुक्तोऽस्ति। सर्वोच्च न्यायालयः वक्फ विध्याधारितानां प्रकरणानां वादश्रवणं करिष्यति। 25,200 वर्षस्य वक्फ संशोधन अधिनियमस्य संवैधानिक वैधतेति विषये अस्य मासस्य 16 दिनाङ्के निर्णयः प्रकाशयिष्यते। भारतस्य मुख्य न्यायाधीशः राजीव खन्ना, न्यायमूर्ति संजय कुमारः, न्यायमूर्ति केवी विश्वनाथन इत्येतेषां न्यायमूर्तीनां पीठः प्रकरणस्यास्य वादश्रवणं करिष्यति। केन्द्र प्रशासनेन ह्यः विषयेऽस्मिन् सर्वोच्च न्यायालये कैविटाख्या संसूचना प्रकाशिता। कैविटाख्यायाः संसूचनायाः तात्पर्यं भवति यत् विनैव अन्यस्य पक्षस्य वादश्रवणात् पूर्वमेव कथमपि प्रतिकूलादेशो न दद्यात् इति। भारतस्य वस्तु सेवा निर्यात विनिमय कीर्तिमतः 20,800 अरब डॉलर मितात् अग्रे गतम्।
वाणिज्य मंत्रालयानुसारं प्राक् वित्तीय वर्षे एतत् 870,700 अरब डॉलर मितम् आसीत्। नवदिल्ल्यां संजाते एकस्मिन् उपवेशने एतानि तथ्यानि उपस्थापितानि जातानि। श्रीगोयलेन इस्राएल हमास संघर्षं, रूस यूक्रेन संघर्षं च समेत्य नैकासु प्रतिकूल परिस्थितिषु च अपि निर्याते सार्वकालिकी उच्च उपलब्धीनामालक्ष्य निर्यातकानां प्रशंसां विहिता। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चल दूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। जैन समुदायस्य 24तमस्य अन्तिमस्य तीर्थंकरस्य भगवतः महावीरस्य जयन्ती अद्य सम्पूर्णे भारतवर्षे धार्मिक आनन्दैः सह आचर्यते। पर्वोऽयं जैन समुदायद्वारा हर्षोल्लासेन आमान्यते। अद्य दिवसे भगवतः महावीरस्य अनुयायिनः प्रार्थनां, रथयात्रां, प्रसाद वितरणं च कुर्वन्ति। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखड़ः, प्रधानमन्त्री नरेन्द्र मोदी च महावीर जयन्तीमालक्ष्य जनेभ्यः शुभकामनाः प्रदत्तवन्तः। एकस्मिन् अन्तर्जालीय पटल सन्देशे प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् भगवतः महावीरस्य आदर्शाः संसारे असंख्य जनान् शक्तिं प्रददति। केन्द्र प्रशासनेन प्रधानमन्त्री पोषण शक्ति निर्माण पीएम पोषण इत्यस्याः योजनायाः अन्तर्गतं सामग्री मूल्ये 9.50% परिमिता वृद्धिः अकरोत्। एषा योजना केन्द्र प्रशासनेन प्रवर्तमाना वर्तते। अस्याः योजनायाः अन्तर्गतं शासकीय अनुदान प्राप्त शासकीय विद्यालयेषु बालवाटिका छात्रेभ्यः अथ च प्राथमिक उच्च प्राथमिक उभयोः कक्षयोः पर्यन्तं 11 कोट्यधिकेभ्यः विद्यार्थिभ्यः मध्याह्न भोजनं प्रदीयते। केन्द्रीय शिक्षा मन्त्रालयेन प्रोक्तं यत् मई मासस्य प्रथम दिवसात् मध्याह्न भोजनस्य नवीन मूल्यं सर्वेषु राज्येषु केन्द्रप्रशासित प्रदेशेषु च प्रवर्तयिष्यन्ति। अनेन कारणेन अस्मिन् वर्षे केन्द्र प्रशासनं 4,500 कोटि रूप्यकाणाम् अतिरिक्तं व्ययं करिष्यति। केन्द्र प्रशासनम् एतदतिरिच्य भारतीय खाद्य निगम इत्यनेन माध्यमेन 26 लक्ष मीट्रिक टन मितं खाद्यान्नं समुपलब्धं कारयति। प्रशासनेन खाद्यान्नस्य 100% व्ययस्य निर्वहणं क्रियते। अस्मिन् 9,000 कोटि रूप्यकात्मकस्य प्रतिवर्षस्य अनुदान राशि तथा च भारतीय खाद्य निगम इति स्थानतः विद्यालयं यावत् खाद्यान्नस्य 100% परिमितं यातायात व्ययं सम्मिलितौ स्तः। आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजना अद्यारभ्य देहली इति केन्द्र शासित प्रदेशेऽपि समारभते। अवसरेऽस्मिन् केन्द्रीय स्वास्थ्य मंत्री जगत प्रकाश नड्डा, दिल्ली प्रदेशस्य मुख्यमंत्री रेखा गुप्ता च उपस्थितौ आस्ताम्। अवसरेऽस्मिन् लाभार्थिभ्यः आयुष्मान कार्ड इत्याख्या चीटिका प्रदीयते। विगत सप्ताहे राष्ट्रिय स्वास्थ्य प्राधिकरणेन अस्याः योजनायाः क्रियान्वयमुद्दिश्य दिल्ली प्रशासनेन सह सन्धिपत्रं हस्ताक्षरितम् आसीत्। अस्मद्वार्ताहरेण विषयमुद्दिश्य संसूचितं यत् अनया योजनया माध्यमेन यत्र जनानां स्वास्थ्य क्षेत्रीय व्ययराशिः 62% आसीत् तत्रैव सम्प्रति राशिरयम् अपचीय 38% सञ्जातमस्ति। चीनदेशस्य निंगबो नगरे क्रीडाङ्गणे एशिया चैम्पियनशिप बैडमिंटन टूर्नामेंट इत्यस्याः प्रतियोगितायाः मिश्रित युगलवर्गस्य प्रागुपान्त्यचक्रे भारतीय दलस्य ध्रुव कपिला, तनिषा क्रेस्टे च प्रवेशोऽधिगत। इतः पूर्वं भारतीय युगल दलेन प्रागुपान्त्यचक्रे चीनी ताइपे दलं पराजितम् आसीत्। अपरतः अस्याः प्रतियोगितायाः महिला एकलवर्गे जापानस्य अकाने यामागुची भारतस्य पीवी सिन्धुं पराजितवती। हॉकी क्रीडामुद्दिश्य भारतीय महिलानां हॉकी क्रीडादलम् ऑस्ट्रेलिया देशस्य यात्रां विधास्यति। ऑस्ट्रेलिया देशेन सह अप्रैल मासस्य 26 दिनाङ्कतः मई मासस्य 4 दिनाङ्कं यावत् 5 क्रीडानां श्रृङ्खला क्रीडिष्यते। आईपीएल क्रिकेट क्रीडामालायाम् अद्य सन्ध्यायां रॉयल चैलेंजर्स बेंगलोर इति दलस्य सामुख्यं डेल्ही कैपिटल्स इति दलेन सह चेन्नई नगरस्थे एम चिन्नास्वामी क्रीडाङ्गणे भविष्यति। इति वार्ताः।